श्रीमद् वाल्मीकिरामायणं युद्धकाण्डं चतुर्दशाधिकशततमः सर्गः। तमुवाच महाप्राज्ञः सोऽभिवाद्यप्लवङ्गमः रामं कमलपत्राक्षं वरं सर्वधनुष्मतां तन्निमित्तोऽयमारम्भः कर्मणाम्यः फलोदयः। तां देवीं शोकसन्तप्तां द्रष्टुमर्हसि मैथिलीं, सा हि शोकसमाविष्टा बाष्पपर्याकुलेक्षणा। मैथिली विजयं श्रुत्वा द्रष्टुं त्वामभिकाङ्क्षति, पूर्वकात् प्रत्ययाञ्चाहत् मुक्तो विश्वस्तया तया द्रष्टमिच्छामि भर्तारम् इति पर्याकुलेक्षणा। एवमुक्तो हनुमता रामो धर्मभृतां वरः। आगच्छत् सहसा ध्यानम् ईषद्बाष्पपरिप्लुतः सदीर्घमभिनिश्वस्य जगतीमवलोकयन् उवाच मेघसङ्काशं विभीषणमुपस्थितं दिव्याङ्गराणां वैदेहीं दिव्याभरणभूषिताम्। इह सीतां शिरस्ना स्नातामुपस्थापय माचिरम्। एवमुक्तस्तु रामेण त्वरमाणो विभीषणः प्रविश्यान्तः पुरं सीतां स्त्रीभिः स्वाभिरचोदयत्। ततः सीता महाभागां दृष्ट्वोवाच विभीषणः मूर्ध्नि बद्धाञ्जलि श्रीमान् विनीतो राक्षसेश्वरः। दिव्याङ्गराघा वैदेही दिव्याभरणभूषिता यानमारोह भद्रं ते भर्ता त्वां द्रष्टुमिच्छति। एवमुक्ता तु वैदेही प्रत्युवाच विभीषणम् अस्नात्वा द्रष्टुमिच्छामि भर्तारं राक्षसेश्वर। तस्यास्तद्वचनं श्रुत्वा प्रत्युवाच विभीषणः यताह रामो भर्ता ते तत्तथा कर्तुमर्हसि। तस्य तद्वचनं श्रुत्वा मैथिली पतिदेवतां भर्तृभक्त्या वृता साध्वी ततेति प्रत्यभाषत। ततः सीतां शिरस्नातां संयुक्तां प्रतिकर्मणा महार्हाभरणोपेता महार्हाम्बरधारिणीम्। आरोप्य शिबिकां सीतां राक्षसैव वहनोचितैः राक्षसैर्बहुभिर्गुप्ता माजहार विभीषणः। सोऽभिगम्य महात्मानं ज्ञात्वापि ध्यानमास्थितम् प्रणतश्च प्रघृष्टश्च प्राप्तां सीतां न्यवेदयत्। तामागतामुपश्रुत्य रक्षो गृहचरोषितां रोषं हर्षं च दैन्यं च राघवः प्रापत् शत्रुहां। ततो यानगतं सीतां सविमर्षं विचारयन् विभीषणमिदं वाक्यम् अहृष्टो राघवो ब्रवीत्। राक्षसाधिपते सौम्य नित्यं मद्विजये रत वैदेही सन्निकर्षं मे क्षिप्रं समभिगच्छतु। तस्य तद्वचनं श्रुत्वा राघवस्य विभीषणः तूर्णमुत्सारणं तत्र कारयामास धर्मवित्। कञ्चुकोष्णीषिणस्तत्र वेत्रजर्जर पानय उत्सारयन्तस्तान् योधान् समन्तात् परिचक्रमुः। वृक्षाणां वानराणां च राक्षसानां च सर्वशः वृन्दान्युत्सार्यमाणानि दूरमुत्तस्तुरन्ततः तेषामुत्सार्यमाणानां निःस्वनः सुमहानभूत्। वायुनोद्धूयमानस्य सागरस्येव निःस्वनः उत्साहर्यमानान् दृष्ट्वा त जगत्यां जात सम्भ्रमान्। दाक्षिण्या तदमर्षाच्च वारयामास राघवः। संरम्भाञ्चाब्रवीत् रामश्चक्षुषा प्रदहन्निव विभीषणं महाप्राज्ञं सोपालम्भमिदं वचः। किमर्थं मामनाधृत्य क्लिश्यतेयं त्वया जनः। निवर्तयैनमुद्वेगं जनोऽयं
स्वजनो मम न गृहाणि न वस्त्राणि न प्राकारस्तिरस्क्रियां नेदृशा राजसत्कार वृत्तमावरणं स्त्रियाः व्यसनेषु न कृत्रेषु न युद्धेषु स्वयंवरे नक्रतौ नौ विवाहे वा दर्शनं दूष्यते स्त्रियाः सैषा विपद्गता चैव कृच्छ्रेण च समन्विता दर्शने नास्ति दोषोऽस्य मत्स्यमीते विशेषतः विसृज्य शिबिकां तस्मात् पद्भ्यामेवापसर्पतु समीपे मम वैदेहीं पश्यन्त्वेते वलौकसः एवमुक्तस्तु रामेण सविमर्शो विभीषणः रामस्योपानृत्यत् सीतां सन्निकर्षं विनीतवत् ततो लक्ष्मणसुग्रीवौ हनुमांशप्लवङ्गमः निशम्य वाक्यं रामस्य बभूर्व्यथिता भृशम् कलत्र निरपेक्षैश्च इङ्गितैर अस्य दारुणैः अप्रतीतमिव सीतायां तर्कयन्ति स्म राघवं लज्जया त्वलीयन्ति स्वेषु गात्रेषु मैथिली विभीषणेनानुगता भर्तारं ताभ्यवर्तत विस्मयाच्च प्रहर्षश्च स्नेहाच्च परिपतिदेवता उदैक्षतमुखं भर्तु सौम्यं साम्यतराननाम् अतः समपनुदन्म मनःक्लमं सा सुचिरमदृष्टं मुदीक्ष्य वै प्रियस्य वदनमुदितपूर्णचन्द्रकान्तं विमलशशाङ्कनिबाननाद् तदासीत् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुर्दशाधिकशततमः सर्गः।